आंखें बंद कीजिए और अपने मन को शांत कीजिए। भक्ति और श्रद्धा के साथ विष्णु सहस्त्रनाम का पवित्र पाठ शुरू करते हैं। ये 1000 नाम आपके जीवन में शांति, समृद्धि और रक्षा लेकर आते हैं। मोक्ष द लाइफ में आपका स्वागत है। शुक्लांबरधर विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागति। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशव पुरुषोत्तमः। सर्वशर्वशिवस्थाणुभूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभु। विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दन। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः। अज सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः। वृषाकपिर्मेघवर्ण श्रीनिवासो विभावसुः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधु। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महद्युतिः। अनिर्देशवपुः श्रीमान् मे आत्मा महात्रिधृत। महेश्वासो महीभर्ता श्रीनिवास सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः। मारीचिर्दमनोहसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः। अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिर।
अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिष स्रग्वी वाचस्पतिरुदारधिः अग्रणीर्ग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनः निवृत्तात्मा संवृतः समभ्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीघरः सुप्रसादः प्रसन्नात्मा विश्वभुद्विधः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयः प्रमेयात्मा विशिष्टः शिष्टकृत्शुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मा पतापनः नद्धस्कश्चाक्षरो मङ्कश्चन्दाक्षुरभोस्तरयुतिः धूरकोंशद्धवा भानु शिशगन्धः सुवेश्वरः दोषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभद्रभवमनाथ प्रभनः पावनावनः पामहापामपृक्तान्तः पामपामप्रदः प्रभः यकादिप्रत्यगावरतु नेत्रमायो महाशनः अपुष्यो व्यक्तरूपश्चासहस्रजिदनन्तजत् अष्टाविशिष्टः शिष्टाष्ट शखं दीनहुषो वृषः क्रोधः क्रोधपृत्तरता विश्वदाहुर्महीधरः क्षपः पथितः प्रारभावासवारुज अपाम्यधरभिस्कानन् प्रणतुतः प्रपिष्ठितः स्कन्दः शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणु भूतादिर्निधिरव्ययः
सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभु विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिर्मेघवर्ण श्रीनिवासो विभावसुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महद्युतिः अनिर्देश्यवपु श्रीमान् मे आत्मा महात्रिधृत महेश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः मारीचिर्दमनोहसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिर अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिष स्रग्वी वाचस्पतिरुदारधिः अग्रणीर्ग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनः निवृत्तात्मा संवृतः समभ्रमर्दनः अह संवर्तको वह्निरनिलो धरणीघरः सुप्रसादः प्रसन्नात्मा विश्वभुद्विधः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयः प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधर
प्रकाशात्मा पतापनः नद्धस्कश्चाक्षरो मङ्कश्चन्दाशुरुभोस्तरयुतिः भूरपों श्रद्धवा भानु शिशगन्धः सुरेश्वरः दोषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभद्रभवमनाथ तभनः पावनावनः पामकृत्तान्तः पामप्रदः प्रभः यकादिदृग्यकावरतु नेत्रमायो महाशनः अपश्यो व्यक्तरूपश्चासहस्रजिदनन्तजत् विशिष्टशिष्टश्च सखं दीनः सौवृषः क्रोधः क्रोधकृत्तरता विश्वदाहुरमहीधरः क्षपः पथितः प्राण भावभावासवारुज अपाम्यधरभिस्कानन् प्रणतुतः प्रपिष्ठितः स्कन्दः शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणुभूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभु विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दन प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूबर शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः
चिदात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणुभूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभु विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दन प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिर्मेघवर्ण श्रीनिवासो विभावसुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महात्रिधृत महेश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः मारीचिर्दमनोहसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिर अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिष स्रग्वी वाचस्पतिरुदारधिः अग्रणीर्ग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनः निवृत्तात्मा संवृतः समभ्रमर्दनः अह संवर्तको वह निरनिलोधरनीघरः सुप्रसादः प्रसन्नात्मा विश्वभुद्विधः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयः प्रमेयात्मा विशिष्टः शिष्टकृत् शुचिः सिद्धार्थः सिद्ध
व्यर्थसङ्कल्प सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृष पर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोत्तुटिधर प्रकाशात्मा प्रतापनः नद्धस्कश्चाक्षरो मङ्कश्चन्दाक्षुरुभोस्तरयुतिः भूरपुंसद्भवा भानु शिशगन्धः सुवेश्वरः दोषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभद्रभवमनाभ प्रभनः पावनावनः पामहापामकृत्तान्तः पामपामप्रदः प्रभः यकादिप्रत्यगावरतु नेत्रमायो महाशनः अकुशो व्यक्तरूपश्चासहस्रजिदनन्तजत् विशिष्टशिष्ट सुखं दीनहुषो वृषः क्रोधः क्रोधकृत्तरता विश्वदाहुर्नहीधरः क्षपः पपितः प्राण भावभावासवारुज अपाम्यधरभिस्कानन् प्रणतुतः प्रपिष्ठितः स्कन्दः शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणु भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभु विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दन प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष
कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिर्मेघवर्ण श्रीनिवासो विभावसुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महद्युतिः अनिर्देशवपु श्रीमान् मे आत्मा महात्रिधृत महेश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः मारीचिर्दमनोहसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिर अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिष स्रग्वी वाचस्पतिरुदारधिः अग्रणीर्ग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनः निवृत्तात्मा संवृतः समभ्रमर्दनः अह संवर्तको वह्निरनिलो धरणीघरः सुप्रसादः प्रसन्नात्मा विश्वभुद्विधः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयः प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मा पतापनः नद्धस्कश्चाक्षरो मङ्कश्चन्दाशुरुभोस्तरयुतिः भूरपुंसद्भवा भानु शिशगन्धः सुरेश्वरः दोषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभद्रभवमनाथ दधनः पावनावनः पामहापामपृक्तान्तः पामपामप्रदः प्रभः यकादिप्रत्यगावरतु नेत्रमायो महाशनः अखशो व्यक्तरूपश्चासहस्रजिदनन्तजत् अष्टाविशिष्टः शिष्टाष्ट शखं दीनः शोभृशः क्रोधः क्रोधकृत्तरता विश्वदाहुर्महीधरः क्षपः पथितः प्राण तारभावासवारुज अपाम्यथ
भगवान विष्णु के इन पवित्र नामों का जाप आपके जीवन में सुख, शांति और समृद्धि लाए। उनकी कृपा सदैव आप पर बनी रहे। ओम नमो भगवते वासुदेवाय। धन्यवाद। मोक्ष द लाइफ के साथ जुड़े रहिए।